हरिः ॐ। अस्य श्रीविष्णुः दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य अस्य श्रीविष्णुर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य अस्य श्रीविष्णुर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दन स्रष्टेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकम् शङ्खबृन्नन्दकी चक्रीति कीलकम् सान्गदन्वा गदाधर इत्यस्त्रम् सान्गदन्वा गदाधर इत्यस्त्रम् रदाङ्गपाणिरक्षोभ्य इति नेत्रम् रदाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामग सामेति कवचम् त्रिसामासामग सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः ऋतुः सुदर्शन काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु प्रीत्यर्थे सहस्रनाम
सहस्रनाम जपे विनियोगः जपे विनियोगः श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानं ध्यानम् क्षीरोदन्वत् प्रदेशे क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत् शुचिमणिविलसत् सैकते सैकते मौक्तिकानां मौक्तिकानां क्षीरोदन्वत् प्रदेशे शुचिमणिविलसत् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत् सैकते मौक्तिकानां सैकते मौक्तिकानां क्षीरोदन्वत् प्रदेशे शुचिमणिविलसत् सैकते मौक्तिकानां क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत् सैकते मौक्तिकानां मालाक्लुप्तासनस्तः मालाक्लुप्तासनस्तः स्फटिकमणिनिभैर् स्फटिकमणिनिभैर् मौक्तिकैर्मण्डिताङ्गः मण्डिताङ्गः मालाक्लुप्तासनस्तः स्फटिकमणिनिभैर् मालाक्लुप्तासनस्तः स्फटिकमणिनिभैर् मौक्तिकैर्मण्डिताङ्गः मौक्तिकैर्मण्डिताङ्गः मालाक्लुप्तासनस्तः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः मालाक्लुप्तासनस्तः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रै शुभ्रैरभ्रैरदभ्रै रूपरिविरचितै रूपरिविरचितै मुक्तपीयूषवर्षै मुक्तपीयूषवर्षै शुभ्रैरभ्रैरदभ्रैर् शुभ्रैरभ्रैरदभ्रै उपरि विरचितैर् रूपरिविरचितै मुक्तपीयूषवर्षै मुक्तपीयूषवर्षै शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षै शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षै आनन्देन पुनीयात् आनन्देन पुनीयात् हरिनलिनगदा हरिनलिनगदा शङ्खपाणिर्मुकुन्दः शङ्खपाणिर्मुकुन्दः आनन्देन पुनीयात् हरिनलिनगदा आनन्देन पुनीयात् हरिनलिनगदा शङ्खपाणिर्मुकुन्दः शङ्खपाणिर्मुकुन्दः आनन्देन पुनीयात् हरिनलिनगदा शङ्खपाणिर्मुकुन्दः आनन्देन पुनीयात् हरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादौ भूपादौ यस्य नाभिर् वियुदसुरनिला वियुदसुरनिला चन्द्रसूर्यौ च नेत्रे चन्द्रसूर्यौ च नेत्रे भूपादौ यस्य नाभिर् भूपादौ यस्य नाभिर् वियुदसुरनिला वियुदसुरनिला चन्द्रसूर्यौ च नेत्रे चन्द्रसूर्यौ च नेत्रे
भूपादौ यस्य नाभिर्वियुधसुरनिलच्चन्द्रसूर्यौ च नेत्रे भूपादौ यस्य नाभिर्वियदसुरनिलचन्द्रसूर्यौ च नेत्रे कर्णावासा शिरौद्यौर् कर्णावासा शिरोद्यौ मुखमपि दहनो मुखमपि दहनो यस्य वास्तेयमब्धिः यस्य वास्तेयमब्धिः कर्णावासा शिरौद्यौर् कर्णावासा शिरोद्यौ मुखमपि दहनो मुखमपि दहनो यस्य वास्तेयमब्धिः यस्य वास्तेयमब्धिः कर्णावासा शिरौद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः कर्णावासा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वम् अन्तस्तं यस्य विश्वम् सुरनरखगो सुरनरखगो भोगी गन्धर्वदैत्यै भोगी गन्धर्वदैत्यै अन्तस्तं यस्य विश्वं सुरनरखगो अन्तस्तं यस्य विश्वं सुरनरखगो भोगी गन्धर्वदैत्यै भोगी गन्धर्वदैत्यै अन्तस्तं यस्य विश्वं सुरनरखगो भोगी गन्धर्वदैत्यै अन्तस्तं यस्य विश्वं सुरनरखगो भोगी गन्धर्वदैत्यै चित्रं रम्यते चित्रं रम्यते तं त्रिभुवनवपुषं तं त्रिभुवनवपुषं विष्णुमीशं नमामि विष्णुमीशं नमामि चित्रं रम्यते तं त्रिभुवनवपुषं चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं मेघवर्णं शुभाङ्गं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सर्वलोकैकनाथं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं
మేఘశ్యామం పీతకౌశేయవాసం శ్రీవత్సాంకం కౌస్తుభోద్భాసితాంగం శ్రీవత్సాంకం కౌస్తుభోద్భాసితాంగం పుణ్యోపేతం పుండరీకాయతాక్షం పుణ్యోపేతం పుండరీకాయతాక్షం వందే విష్ణుం సర్వలోకైకనాథం వందే విష్ణుం సర్వలోకైకనాథం మేఘశ్యామం పీతకౌశేయవాసం శ్రీవత్సాంకం కౌస్తుభోద్భాసితాంగం మేఘశ్యామం పీతకౌశేయవాసం శ్రీవత్సాంగం కౌస్తుభోద్భాసితాంగం పుణ్యోపేతం పుండరీకాయతాక్షం పుణ్యోపేతం పుండరీకాయతాక్షం విష్ణుం వందే సర్వలోకైకనాథం విష్ణుం వందే సర్వలోకైకనాథం నమః సమస్తభూతానాం నమః సమస్తభూతానాం ఆదిభూతాయ భూభృతే ఆదిభూతాయ భూభృతే అనేకరూపరూపాయ అనేకరూపరూపాయ విష్ణవే ప్రభవిష్ణవే విష్ణవే ప్రభ విష్ణవే నమః సమస్తభూతానాం ఆదిభూతాయ భూభృతే నమః సమస్తభూతానాం ఆదిభూతాయ భూభృతే అనేకరూపరూపాయ విష్ణవే ప్రభవిష్ణవే అనేకరూపరూపాయ విష్ణవే ప్రభ విష్ణవే సశంఖచక్రం సకిరీటకుండలం సశంఖచక్రం సకిరీటకుండలం సపీతవస్త్రం సరసీరుహేక్షణం సపీతవస్త్రం సరసీరుహేక్షణం సహారవక్షస్థలశౌభికౌస్తుభం సహారవక్షస్థలశోభికౌస్తుభం నమామి విష్ణుం శిరసా చతుర్భుజం నమామి విష్ణుం శిరసా చతుర్భుజం సశంఖచక్రం సకిరీటకుండలం సపీతవస్త్రం సరసీరుహేక్షణం సశంఖచక్రం సకిరీటకుండలం సపీతవస్త్రం సరసీరుహేక్షణం సహారవక్షస్థలశోభికౌస్తుభం నమామి విష్ణుం శిరసా చతుర్భుజం సహారవక్షస్థలశోభికౌస్తుభం నమామి విష్ణుం శిరసా చతుర్భుజం ఛాయాయాం పారిజాతస్య ఛాయాయాం పారిజాతస్య హేమసింహాసనోపరి హేమసింహాసనోపరి ఆసీనమంబుదశ్యామం ఆసీనమంబుదశ్యామం మాయతాక్షమలంకృతం మాయతాక్షమలంకృతం ఛాయాయాం పారిజాతస్య హేమసింహాసనోపరి ఛాయాయాం పారిజాతస్య హేమసింహాసనోపరి ఆసీనమంబుదశ్యామం మాయతాక్షమలంకృతం
कृतम् आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये सहितं कृष्णमाश्रये चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरिः ओम्।